प्रित्र्यते श्री गुरु वीरलिंगेश रस स्वामी देवदा प्रित्र्यते शतरुद्रिया जपा अभिषेकयोर विनियोग सकलस्य रुद्र अध्यायस्य श्री रुद्रो देवता एकागायत्री चंद आदि स्त्रो नश्मस्तिस्त्र अंबे सप्त स्कंदिलत्नोदिस्रा नश्मस्तिस्त्र

यस्तमे प्रियञ्चमे कामस्तमे कामश्चमे सोमनसश्चमेण शिष्ठोदकास्नानं समर्पयामि ॐ अस्रवाचिनो गव्या सोमासु सो वैश्वयः शुक्रासुवीरया शुमः लिङ्गरूपिणे श्रीसाम्भाय नमः भवानिशङ्करस्वामिने नमः श्रीगुरुवीरलिङ्गेश्वरस्वामिदेवतायै नमो नमः